सादृश्यं कलयाम्बुधिर्वहति यत् सादृश्यं कलयाम्बुधिर्वहति यत् कामाक्षि मन्दस्मितम् कामाक्षि मन्दस्मितम् शोभामोष्टरुचाम्बविद्रुमभवाम् शोभामोष्टरुचाम्भविद्रुमभवाम् एतद्भिदां ब्रूमहे एतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पभौ एकस्मादुदितं पुरा किल पपौ सर्वः पुराणः पुमान् सर्वः पुराणः पुमान् एतन्मध्ये समुद्भवं रसयते एतन्मध्ये समुद्भवं रसयते माधुर्यरूपं रसम् माधुर्यरूपं रसम् सादृश्यं कलयाम्बुधिर्वहति यत् कामाक्षि मन्दस्मितम् शोभामोष्टरुचाम्बविद्रुमभवाम् एतद्भिदां ब्रूमहे एतस्मादुदितं पुरा किल पभो सर्वः पुराणं पुमान् एतन्मध्ये समुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः पत्रश्रीजुषि सञ्चलास्मितरुचः कामाक्षि ते कोमलाः कामाक्षि ते कोमलाः सन्ध्याधिधितिरञ्चिता इव मुहुः सन्ध्यादीर्घितिरञ्जिता इव मुहुः सान्द्रादरज्योतिषा सान्द्राधरज्योतिषा व्यालोलामलशारदा प्रशकल व्यालोलामलशारदा प्रशकल व्यापारमातन्वती व्यापारमातन्वते उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्ध्याधिधितिरञ्चिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदा प्रशकल व्यापारमातन्वती
क्षीरं दूरत एव तिष्ठतु कथम् क्षीरं दूरत एव तिष्ठतु कथम् वैमल्यमात्रादिदम् वैमल्यमात्रादिदम् मातस्ते सगपाठभीतिमयताम् मातस्ते सह पाटवीतिमयताम् मन्दस्मितैर्मञ्जुलैः मन्दस्मितैर्मञ्जुलैः किं चेयं तु भिदास्ति दोहनवशाद् किं चेयं तु बिधास्ति दोहनवशाद् एकं तु सञ्जायते एकं तु सञ्जायते कामाक्षी स्वयमर्पितं प्रणमताम् कामाक्षी स्वयमर्पितं प्रणमताम् अन्यत्तु दोधोह्यते अन्यत्तु दोदुह्यते क्षीरं दूरत एव तिष्ठतु कथम् वैमल्यमात्रादिदम् मातस्ते सगपाठभीतिमयताम् मन्दस्मितैर्मञ्जुलैः किं चेयं तु भिदास्ति दोहनवशाद् एकं तु सञ्जायते कामाक्षी स्वयम् अर्पितं प्रणमताम् अन्यत्तु दोधोह्यते कर्पूरैरमृतैर्जगज्जननि ते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविदये तत्तादृङ् मम तापशान्तिविदये किं देवि मन्दायते किं देवि मन्दायते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविदये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी
मध्ये गर्भितमञ्जुवाक्यलहरी माध्वी झरी शीतला माध्वीजरी शीतला मन्दारस्तबकायते जननि ते मन्दारस्तबकायते जननि ते मन्दस्मितांशुच्छटा मन्दस्मितांशुच्छटा यस्या वर्धयितुं मुहुर्विकसनम् यस्या वर्धयितुं मुहुर्विकसनम् कामाक्षि कामद्रुहः कामाक्षि कामद्रुहः वल्गुर्वीक्षण विभ्रमव्यतिकरः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायते वासन्तमासायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितांशुच्छटा यस्या वर्धयितुं मुहुर्विकसनम् कामाक्षि कामद्रुहः वल्गुर्वीक्षण विभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्याणं गिरिसार्वभौमतनये कल्लोलयस्वाशु मे कल्लोलयस्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवया पेशला मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्धितुः श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुर्लम्बते उरो मध्ये मुहुर्लम्बते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयस्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्धितुः उरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशाम् बिभ्राणा शरदभ्रविभ्रमदशाम्
विद्योतमानाप्यसौ विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारारसम् कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगति आश्चर्यं शिशिरीकरोति जगतिः आलोक्य चैनामहो आलोक्य चैनामहो कामं केलति नीलकण्ठहृदयम् कामं केलति नीलकण्ठहृदयम् कौतूहलान्दोलितम् कौतूहलान्दोलितम् बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगति आलोक्य चैनामहो कामं केलति नीलकण्ठहृदयम् कौतूहलान्दोलितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्छायितम् अत्यच्च गुच्छायितम् वक्त्रेन्दुश्च विसिन्धुवीचिनिचये वक्त्रेन्दुश्च विसिन्धुवीचिनिचये तेन प्रतानायितम् फेन प्रतानायितम् नैरन्तर्यविजृम्भितस्तनतटे नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितम् नैचोलपट्टायितम् कालुष्यं खभलीकरोतु मम ते कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् कामाक्षि मन्दस्मितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्छायितम् वक्त्रेन्दुश्च विसिन्धुवीचिनिचये फेन प्रतानायितम् नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितम् कालुष्यं खभलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रता व्यर्थैव सापप्रता कामाक्षि
ध्रुवमीदृशं यदि भवेद् कामाक्षी ध्रुवमीदृशं यदि भवेद् एतत् कथं वा शिवे एतत् कथं वा शिवे मन्दारस्य कथालवं न सहते मन्दारस्य कटालवं न सहते मत्नाति मन्दाकिनीम् मत्नाति मन्दाकिनी इन्दुं निन्दति कीर्तितेऽपि कलशी इन्दुं निन्दति कीर्तितेऽपि कलशी पाधोधिमीर्ष्यायति पाथोधिमीर्ष्यायते पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रता कामाक्षी ध्रुवमीदृशं यति भवेद् एतत् कथं वा शिवे मन्दारस्य कटालवं न सहते बध्नादिमन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशी पाथोधिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुताम् विश्वेषां नयनोत्सवं वितनुताम् विद्योततां चन्द्रमाः विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी विख्यातो मदनान्तकेन मुकुटीम् मध्ये च सम्मान्यताम् मध्ये च सम्मान्यताम् किं जातमनेन हाससुषमाम् किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशाम् कालङ्कीमवलम्बते खलु दशाम् कल्माषहीनोऽप्यसौ कल्माषहीनोऽप्यसौ विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशाम् कल्माषहीनोऽप्यसौ चेतशीतलयन्तु नः पशुपतेः चेतः शीतलयन्तु नः पशुपतेः आनन्दजीवातवः आनन्दजीवातवः नम्राणां नयनाद्वसीमसु
नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमाः शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकर संसाराख्यसरोरुहाकर कलिकारे तुषारोत्तराः कलिकारे तुषारोत्कराः कामाक्षि स्मर कीर्तिबीजनिकराः कामाक्षी स्मर कीर्तिभीजनिकराः त्वन्मन्दहासाङ्कुराः त्वन्मन्दहासाङ्कुराः चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकर कलिकारे तुषारोत्तराः कामाक्षि स्मर कीर्तिबीजनिकराः त्वन्मन्तहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कर्मौघाख्यतमकचाकचिकरान् कामाक्षि सञ्चिन्तये कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितम् ये वक्त्रं शिशिरश्रियो विकसितम् चन्द्रातपाम्बोरुह चन्द्रातपाम्बोरुह द्वेषोद्घोषणचातुरीं युवतिर द्वेषोद्घोषणचातुरीमिव तिर कर्तुं परिष्कुर्वती कर्तुं परिष्कुर्वते कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितम् चन्द्रातपाम्बोरुह त्वेषोद्घोषणचातुरीं युवतिर कर्तुं परिष्कुर्वती कुर्युर्नः कुलशैलराजतनये कुर्युर्नष्कुलशैलराजतनये कूलङ्कषं मङ्गलम् कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे कुन्दस्पर्धनचुञ्चवस्तव
मन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनम् ये कामाक्षि समस्तसाक्षिनयनम् सन्तोषयन्तीश्वरम् सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः पुंसामसाधारणाः कुर्युर्न कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनम् सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना सम्रेण स्नपयस्व कर्मकुहना चोरेण माराघम चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषाम् व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा अक्षीणलक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुष कामाक्षी स्मितकन्दलेन कलुष स्फोटक्रियाचुञ्चुना स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरन कारुण्यामृतवीचिका विहरन प्राचुर्यधुर्येण माम् प्राचुर्यधुर्येण माम् कम्रेण स्नपयस्व कर्मकुहना चोरेण माराघम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुष स्फोटक्रियाचुञ्चुना कारुण्यामृतवीचिका विहरन प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतम् त्वन्मन्दस्मितकन्दलस्य नियतम् कामाक्षि शङ्कामहे कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितः बिम्बः कश्चन नूतनः प्रचलितः नैषाकरश्रीकरः नैषाकरः शीकरः
क्षीरपयोनिधिः प्रतिनिधिः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका स्वर्वाहिनी वीचिका बिम्बो कोऽपि विडम्ब एव कुहना बिभ्वो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः मल्लीमतल्लीरुचः त्वन्मन्दस्मितकन्धलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितः नैषाकरश्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्वो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तमिलत् सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे अम्बध्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यताम् मङ्क्त्वा विधूय व्यताम् आनन्दोदय सौदशृङ्गपदवीम् आनन्दोदय शौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति आरोढुमाकाङ्क्षति दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यताम् आनन्दोदय सौदशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नम्राणां नगराजशेखरसुते नाकालयानां पुरः नाकालयानां पुरः कामाक्षी त्वरया विपत्प्रशमेन कामाक्षी त्वरया विपत्प्रशमेन कारुण्यदाराः किरन् कारुण्यधाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन्
आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते आनन्दबीजानि ते नासीरे मृदुहासयेव तनुते नासीरे मृदुहासयेव तनुते नाते सुधाशीतलः नाते सुधा शीतलः नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षी त्वरया विपत्प्रशमेन कारुण्यदाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहासयेव तनुते नाते सुधाशीतलः कामाक्षी प्रतमानविभ्रमनिधिः कामाक्षी प्रतमानभिभ्रमनिधिः कन्दर्पदर्पप्रसूः कन्धर्पदर्पप्रसूः मुग्धस्ते मृदुहासयेव गिरिजे मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् मुष्णातु मे किल्बिषम् यं द्रष्टुं विदिते करग्रहभूमे यं द्रष्टुं विहिते करग्रहउमे शम्भुस्त्रपामीलितम् शम्भुस्त्रपामीलितम् स्वैरं कारयति स्म ताण्डवविनोद वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना आनन्दिना तण्डुना कामाक्षी प्रतमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रहभूमे शम्भुस्त्रपामीलितम् स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमम् कर्मग्रन्थिनियन्त्रितैरसुगमम् कामाक्षि सामान्यतः कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मूढस्य मे मौक्तिकम्
मार्गं दर्शयतु प्रदीप इव ते मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् मन्दस्मितश्रीरियम् सुन्नं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमम् कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यम् एव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिर्येव निर्मलतरम् ज्योत्स्नाकान्तिभिरेव निर्मलतरम् नैशाकरं मण्डलम् नैशाकरं मण्डलम् हंसैर्येव शरद्विलाससमये हंसैरेव शरद्विलाससमये व्याकोचमम्बोरुहम् व्याकोचमम्भोरुहम् स्वच्छैर्येव विकस्वरैरुदुघणैः स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः कामाक्षिबिम्बं धिवः पुण्यैर्येव मृदुस्मितैस्तव मुखम् पुण्यैरेव मृदुस्मितैस्तव मुखम् पुष्णादिशोभाभरम् पुष्णातिशोभाभरम् ज्योत्स्नाकान्तिभिर्येव निर्मलतरम् नैशाकरं मण्डलम् हंसैर्येव शरद्विलाससमये व्याकोचमम्बोरुहम् स्वच्छैर्येव विकस्वरैरुडुघणैः कामाक्षिबिम्बं दिवः पुण्यैर्येव मृदुस्मितैस्तव मुखम् पुष्णाति शोभाभरम्।